नमो नमः। इदानीं वयं तिरुपतिस्थे राष्ट्रीयसंस्कृतविश्वविद्यालये प्रचाल्यमान सम्मेलने भारतीयविज्ञानसम्मेलने समुपस्थिताः स्मः। अत्र विश्वविद्यालयपक्षतः भारतीयज्ञानपरम्परायाम् अस्माकं ऋषयः महर्षयश्च ईदृशं महती ज्ञानं वैशिष्ट्यञ्च ग्रन्थानां ज्ञानानां प्रसारितं तद् लोकोपकाराय अत्र प्रदर्शनीरूपेण प्रदर्शिता वर्तते। एकैकं वयं पश्यामः। एते सन्ति महर्षि विश्वामित्रः। एते तु भगवान् रामस्य द्वितीयः गुरुः इति वक्तुं शक्नुमः। यतोहि प्रथमो गुरुः माता भवति इति कृत्वा द्वितीयः गुरु एते। द्वितीयम् अत्र एते तु शुक्राचार्यः राक्षसानां गुरवः भवन्ति। भवन्तः जानन्त्येव। एतेषां महती वैशिष्ट्यं भाषाद्वये उल्लिखिता वर्तते। अत्र इदानीम् एते सन्ति पञ्चशिख महर्षयः। एते तु साङ्ख्यकारिका अथवा दर्शनशास्त्रस्य महती चर्चा कृता वर्तते। साङ्ख्यदर्शनस्य तदपि। एते तु नागार्जुन, तथैव देवर्षि नारदः, तथैव धौम्य, तथैव नचिकेता। एतेषां नचिकेता इत्याख्यानां महती उपाख्यानम् उपनिषद्ग्रन्थेषु विचारितं वर्तते। एते धन्वन्तरी महर्षि, एते द्रधाबल, एते व्योमशिवाचार्यः, एते दत्तात्रेयः, तथैव महर्षि जैमिनिः, येन पूर्वमीमांसा रचिता अस्ति। एते जीवककौमारभच्च, तथैव चार्वाकः। अनेन नास्तिकं दर्शनं प्रणीतं वर्तते। एते तु त्वष्टा महर्षयः। अत्र मन्त्रमपि सस्वरं प्रदर्शितं वर्तते। प्रथमभाजयशस इति। तथैव एते सुप्रसिद्धः कौटिल्यः, चाणक्यः। एतेषां नीति महती प्रख्याता वर्तते। तथैव च्यवन ऋषिः। अपि च अत्र सन्ति आचार्यचरकः। चरकमहर्षेः नाम बहवो ग्रन्थाः औषधिविज्ञाने लिखिताः वर्तते। एते गौतममहर्षि, अक्षपादगौतम इत्यपि अस्य नाम अस्ति। एतेन न्यायशास्त्रं प्रणीतं वर्तते। तथैव अत्र गार्गी। एते तु वस्तुतः बहु न्यूने जीवने एव महती ब्रह्मवादिनी, ब्रह्मविषये ज्ञानं प्राप्तवती अस्ति। एतेषां गार्गी इत्याख्यानां साक्षात् महर्षि याज्ञवल्क्येन शास्त्रार्थ ब्रह्मविषये जातमिति बृहदारण्यकोपनिषदि पठितं वर्तते। विश्ववारा इति अस्ति। महर्षि वाल्मीकिः, तथैव महात्मा विदुरः। महाभारते विदुरनीतेः चर्चा अस्माभिः दृष्टा वर्तते। एको धर्मः परमश्रेयः, क्षैमका शान्तिरुत्तमा, द्विद्वैका परमातृप्तिः, असिंहसैका सुखावहा इति।